नमस्कार आप सबों का संस्कृत में समाचार सुनने के लिए। आइए हम सब सुनते हैं आज के ताजा समाचार को। नमः संस्कृताय सम्प्रति वार्ता श्रूयन्ताम्। अटल सेतोरुपरि वाहन संचारः मुंबई मुंबई नवी मुंबई नगरयोः सम्पर्कं साधयति अटल सेतुः। अयं भारतवर्षस्य दीर्घतमः समुद्रसेतुः। गत जनवरी मासस्य 13 दिने सेतुरयं संचाराय मुक्तोऽभवत्। अगस्ट 6 दिनं यावत् अस्य सेतोरुपरि 50 लक्षतोपि अधिकानि वाहनानि सञ्चारम् अकुर्वन् इति श्रूयते। एवं भारतवर्षम् अभिवर्धिशिष्ट श्रोतारः अग्रिमवार्तां पुनः शृणुमः पश्यामः। श्री कृष्ण जन्माष्टमी आचरिता काठमांडू नेपाल देशे आगस्ट मासस्य 6 दिनाङ्के श्रीकृष्ण जन्माष्टमी वैभवेन आचरिता। नेपाल देशस्य दिनदर्शिन्यां भद्राख्ये मासे भगवता श्रीकृष्णस्य जन्मसमर्थं प्रतिवत्सरमपि पर्व आचर्यते। पटान वसंत पूर्णनगरयोः श्रीकृष्ण देवालयेषु भक्ताः सहस्रशः सम्मिलिताः अवर्तन्त। नगरस्य चत्वरे नेपाल देशस्य संगीत कार्यक्रमाः आयोजिताः आसन्। नेपाल देशस्य अध्यक्षः रामचंद्र पौडेल श्रीकृष्णस्य जन्मोत्सवं निमित्तीकृत्य देवालये पूजां निरवहत्। श्रीकृष्ण जन्माष्टम्याः पर्व समये राज्याणां मुख्यस्थाः प्रतिवर्षं देवालयान् गत्वा प्रार्थयन्ते। स एव अत्र संप्रदाय प्रधानमंत्री केपी शर्मोली श्रीकृष्ण जन्माष्टम्याः सुसंदर्भे जनेभ्यः शुभाशयान् व्यतरत्। अस्मिन्नेव समये नेपाल देशस्य पश्चिम भागे शिव पार्वत्योः आराधनात्मकं गौराख्यं पर्व आचरितम्। तन्निमित्तं शेष पूजा अकारि। श्रोतारः अग्रे सरामः। पीएम जन धन योजना ये दशकं नवदेहली केंद्र सर्वकारस्य प्रधानमंत्री जन धन योजना अद्य 28 दिनाङ्के 10 वर्षाणि समापयत्। 10 वर्षेषु आहत्य 53 कोट्यधिकाः भारत प्रजाः एतत् योजनायाः फलानुभविनो वर्तन्ते। अस्मिन् सन्दर्भे प्रधानी नरेंद्र मोदी सर्वान् फलानुभविनः अभ्यनन्दत्। अपि च योजनायास्याः यशसे सहकृतवन्तः इति धन्यवादान् समर्प्य सामाजिके अन्तर्जाले सन्देशं प्रादात्। जनधन योजना इयम् आर्थिक साहाय्यं प्रजाभ्यः प्रादात्। विशिष्य महिलाभ्यः युवकेभ्यः आर्थिक स्तरे निम्ने विद्यमानेभ्यः बहुपकारिणी संजाता इति असूचयत्। केंद्र सर्वकारस्य वित्त सचिवा निर्मला सीतारमण आर्थिक रीत्या पृष्ठतो विद्यमाना जनधन मोबाइल आधार पत्रैः योजनायं नैजान् फलानुभविनः प्राप्नुवन्ति। ते एतद् योजनया तृप्तिकरं जीवनं यापयन्तः सन्ति इति अकथयत्। प्रिय मित्राणि, संस्कृत वार्तां पुनः शृणुमः। नूतनं गांधी भवनं निर्मीयमानम् अस्ति। मैसूरु अस्मिन् नगरे नूतनं गांधी भवनं ₹1,00,00,000 व्ययेन सर्वकारेण निर्मीयमानम् अस्ति। प्रथमं गांधी भवनं मैसूरु विश्वविद्यानिलयस्य मानस गंगोत्री परिसरे अविद्यत। मैसूरु नगरस्य सिद्धार्थ विस्तरणे नूतनं गांधी भवनं निर्मितकल्पः। अत्र गांधी विचाराणां प्रचारो गांधी भवनस्य उद्देश्यः गांधी महात्मा अहिंसायाः सत्यस्य सरल जीवनस्य च संकेतः आसीत्। तस्य सत्यत्वं साधयितुं भवनस्य निर्माणम्। तमुद्देश्यं साधयितुं गांधी भवनस्य निर्माणं तत्र साफल्यं सिद्धेत् इति सकलानाम् आशय। प्रिय श्रोतारः अग्रे नूतन वार्तां पुनः शृणु। बंधनं नियमानुसारे प्यारिस नगरे टेलीग्रामाख्य तंत्रांश संस्थायाः संस्थापकस्य मुख्य कार्यनिर्वाहक अधिकारिणश्च पावेल डुरोवस्य बंधनं तु न्यायाङ्गान्वेषणस्य अधिनियमानुसारम् एव कृतमस्ति, न एव राजकीय निर्णयः इति फ्रांस देशस्य अध्यक्षः इम्मानुवेल मैक्रोनः ब्रवीत्। फ्रांस देशस्य भूमौ टेलीग्रामाख्य लघुतन्त्रांश संस्थायाः अध्यक्षस्य बन्धनम् अभूत्।
तच्च नियमानुसारी एव फ्रांस देश अभिव्यक्ति संवहन स्वातंत्र्याय नवीनता उद्यमशीलतयोः मनोभावाय च गहनतया बद्धः वर्तते इति सः प्रत्यपादयत्। लघुतन्त्रांश द्वारा अपराधात्मक क्रियाकलापाः अक्रियन्त इति आरोपं निमित्तीकृत्य 39 वर्षवयाः पावेल डोरोव वर्यः बद्धः अस्ति। अग्रिमवार्तां पुनः शृणुमः। प्रशंसने तलाखतनं बहरेच प्रधानिनं मोदीम् उत्तर प्रदेशस्य मुख्यमन्त्रिणं योगी आदित्यनाथं प्राशंसत् इति स्वपत्नी पतेः तलाक प्रादात् घटना एषा अयोध्यायां प्रवृत्ता। पत्न्या कृतस्य आरोपानुसारं पतेः तद्गृहस्थान् विरुद्ध्य प्रकरणं पंजीकृतं वर्तते। मरियम अरशद दंपती अयोध्यायां गमनसमये नगर सौन्दर्यं दृष्ट्वा मरियम प्रधानिनं मुख्यमन्त्रिणं स्वपतेः पुरः प्रशंस। एतद् असहमानः पतेः तद्गृहस्थाः मरियम निन्दित्वा ताडयित्वा उष्णाहारं तस्यां क्षिप्त्वा त्रिवारं पतेः तलाक इति उदचरत्। ततः मरियम पितृगृहम् आगत्य ततः आरक्षकालये आरोपस्य पञ्जीकरणम् अकरोत्। प्रियमित्राणि अग्रिमवार्तां पुनः शृणु। स्वर्णालङ्कृताः भक्ताः तिरुमले विश्वस्य अत्यन्तं श्रीमतो देवालये श्रीवेङ्कटेश्वरस्य दर्शनाय स्नेहिताः पुण्यपत्तनात् 18 कोटि रूप्यकाणां स्वर्णाभरणैः अलङ्कृताः समागत्य सर्वेषां लक्ष्यम् आकर्षन्। सन्नी नाना साप बाघचौटे संजय दत्तात्रेय गुज्जर प्रेति सोनेश मित्रत्रय सन्नी संजयौ पुन्नानगरी युवकौ नाना उद्यमान कुरुतः सामान्यतः स्वशरीरे चतुर्पञ्च इति केजि परिमितं स्वर्णाभरणा धारणम् एतयोः रूढे। एतयोः समीपे स्वर्णलिप्तानि कार्यानं द्विचक्रिका चरवाणी साधनं घटिवस्त्रं पादरक्षादिकानि वर्तन्ते। प्रिय श्रोतारः अग्रिम वार्तां पुनः वयं पठामः शृणुमः। गजानां प्रसाद प्रवेशः मैसूर राज्य पर्वणे दशहरा महोत्सवे भागग्रहणाय वनात् नगरम् आगतान् गजान् प्रासादे शुक्रवासरे प्रातः सांप्रदायिक रीत्या पूजां कृत्वा स्वागतं व्याहृतम्। नगरस्य अरण्य भवनतः प्रासादस्य जय मार्तांड द्वारं प्रते अभिमन्यु नेतृके नवगजाः समागच्छन्। स्वागते सीएआर दलस्य आरक्षकाः गौरवरक्षाम् अर्पयन्। ततः गजद्वारे सर्वे गजान् पूर्वदिशि शरण्यां स्थापयित्वा वेदघोषेण पूजां कृता। एतत् सन्दर्भे हस्तिपकेभ्यः नित्य उपयोगी वस्तूनां स्यूताः विक्रीणाः। नव गजेषु एकलव्य नामको गजः ऐदं प्रथमतया प्रासादं प्रति दशरोत्सवाय समागच्छत्। प्रिय श्रोतारः सर्वाः वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः भिन्नवार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। नमः संस्कृताय। जयतु संस्कृतम जयतु। साथियों, यदि आप पहली बार इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकॉन बटन ऑन करेंगे।